विद्याबलं चन्द्रबलं तदेव विद्याबलं दैव बलं तदेव लक्ष्मीपदे ते स्मरामि। विनायकं गुरुं ब्रह्मा विष्णुमहेश्वरान् गुणविशेषेण विशिष्टायां शुभपुण्यतिथौ शास्त्र श्रुति स्मृति पुराण पुण्यफल प्राप्त्यर्थं श्री परमेश्वर प्रीत्यर्थं गोत्र शाण्डिलासदैवेति त्रिप्रवरान्त शाण्डिल्यगोत्रोत्पन्नः नाम शर्मणः अहं म्हणायचं सपत्नीकः मम अस्माकं सर्वेषां साई भक्त जनानां सकुटुंबानां द्विपद चतुष्पद सहितानां क्षेम स्थैर्य आयुः आरोग्य ऐश्वर्य अभिवृद्धि अर्थं समस्त मंगल अवाप्ति पूर्वकं मनोकामना सिद्ध्यर्थं शान्त्यर्थं पुष्ट्यर्थं तुष्ट्यर्थं आदित्यादि नवग्रहाणाम् अनुकूलता सिद्ध्यर्थं एकादश स्थान स्थितवत् शुभफल प्राप्त्यर्थं यागस्य मुख्यदेवता कृपाप्रसाद सिद्ध्यर्थं तस्य कृपाप्रसादेन मम सर्व भक्त जन कुटुंबानां गृहमध्ये सुखशांति पूर्वकम् अखिल ऐश्वर्यादि प्राप्त्यर्थं गृहमध्ये उत्पन्न नाना विध क्लेश बाधा पीडा उपद्रव काम याग अख्यं कर्म अहं प्रतिनिधि तत्रादौ निर्विघ्नदातिर्जा पञ्चदारमानदेवे पवित्रं गुरुचासना पूर्णवकेशिरूपाख्ये मौजयोनिधभक्षणे देवी वन्दे चामुण्डेय पराजरे अवतरवन्दे भूताय स्वाहा। ॐ चन्द्रमा चक्षुः सूर्यो जायत मुखानिर्जाग्रे च प्राणात् भैरो जायत तदैव उषरा ॐ नाभ्यासे तदरिकं ज्येष्ठाद्य सभावर्धना पद्भ्यामो वैर्जरोद्रा तथा लोकां गणपत्या आवाहने विनियोगः। ॐ गणानान्त्वा गणपतिमवामे कविं कवीनामुपमश्रवसमां ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पदान शृण्वन्तु दिवि श्रीरसादना। गणपतये नमः। गणपतये नमः। शूर्पकर्णं गजवक्त्रं चतुर्भुजं पाशाङ्कुशधरं जय सिद्धि विनायकाय नमः। चिन्तयामि दिव्याय जन्मने स्वातन्त्र्याय स्ववीतुराम्ने स्वातन्त्र्यमित्राय वरुणाय वायवे बृहस्पतये मधुमारयन्ते हेतोर्वेन्द्रं स्तवाभिषानवस्वस्वराजां नराधसामृतिषन्नः प्रस्तोषुषसामगीयमाना अभिराधसायुरथ आनो वरदक्षः सुप्रतिष्ठितमस्तु। ॐ भूर्भुवः महागणपतये नमः। वस्त्रोपवस्त्रार्थं कार्पासनिर्मितवस्त्रं समर्पयामि। ॐ भूर्भुवः आचमनेयं समर्पयामि। ॐ भूर्भुवः महागणपतये नमः। लेपनार्थे चन्दनं समर्पयामि। ॐ भूर्भुवः महागणपतये नमः। करुणार्थे अक्षतान् समर्पयामि। भूर्भुवः महागणपतये नमः। सिद्ध्यै नमः। सिद्ध्यै नमः। हरिद्रां कुङ्कुमं सौभाग्यमङ्गलद्रव्यैः महागणपतये नमः। धूपं समर्पयामि। ॐ भूर्भुवः महागणपतये नमः। दीपं समर्पयामि। ॐ भूर्भुवः महागणपतये नमः। नैवेद्यार्थं नैवेद्यं समर्पयामि। ॐ सत्यन्वलेन पूजयामि। ॐ प्राणाय स्वाहा। अपानाय स्वाहा। ॐ व्यानाय स्वाहा। प्राणाय स्वाहा। ॐ समानाय स्वाहा। ॐ ब्रह्मणे स्वाहा। इमे प्रसन्न पूजा विलासि लोकरक्षकम् अनायकैकनायकं विनाशिते भदैत्यकं नताशुभाशुनाशकं नमामि तं विनायकं न तेतराधिभीतरं तं विनायकं नमामि तं विनायकम्। दूर्वाङ्गुरे पुष्पमाला आलो असेमि तव दर्शनाला विद्याधनाने मददोषभावे लम्बोदराहे वरदानयावे पूजा यथा सादानयावे हाकारितोनि तुजनावयाला वन्दूनि देवे चरणाम्बुजाला अज्ञानमाझे अवघे हरावे लम्बोदराहे वरदानयावे गंभीर दीप्ति तव मोहिनीरे चित्ताश्रयाचलशान्तवीरे मायाळुनिया मद उद्धरावे लम्बोदराहे वरदानयावे मूर्ति तुझी नित्य पहात दावी नेत्रे सदा मोहकही प्रभावी आशीर्वचे मंगल नित्य भावे लंबोदराहे वरदान द्यावे। गणपति बप्पा मोरया कार्यमे सदेवायातो प्रसन्ने द्वैभागरे विघ्नानायान्तो सर्वाणि सुरनायको महागणपतये नमः। प्रार्थनां समर्पयामि। अनया विघ्नेश्वर पूजया सकलविघ्नहर्ता बुद्धिप्रदाता महागणपते प्रियतां नमः।